ఓం కౌసల్యా సుప్రజా రామ పూర్వా సంధ్యా ప్రవర్తతే. ఉత్తిష్ఠ నరశార్దూల కర్తవ్యం దైవమాహ్నికం. కౌసల్యా సుప్రజా రామ పూర్వా సంధ్యా ప్రవర్తతే. ఉత్తిష్ఠ నరశార్దూల కర్తవ్యం దైవమాహ్నికం. ఉత్తిష్ఠోత్తిష్ఠ గోవింద ఉత్తిష్ఠ గరుడధ్వజ ఉత్తిష్ఠ కమలాకాంత త్రైలోక్యం మంగళం కురు. ఉత్తిష్ఠోత్తిష్ఠ గోవింద ఉత్తిష్ఠ గరుడధ్వజ ఉత్తిష్ఠ కమలాకాంత త్రైలోక్యం మంగళం కురు. మాతః సమస్త జగతాం మధుకైటభారేర్వక్షో విహారిణి మనోహర దివ్యమూర్తే శ్రీ స్వామిని శ్రుతజన ప్రియదానశీలే శ్రీ వెంకటేశ దయితే తవ సుప్రభాతం. తవ సుప్రభాతమరవిందలోచనే భవతు ప్రసన్న ముఖచంద్రమండలే విధిశంకరేంద్ర వనితాభిరర్చితే వృషశైలనాథ దయితే దయానిధే. అత్రయాది సప్తర్షయः సముపాస్య సంధ్యాం ఆకాశసింధుకమలాని మనోహరాణి ఆదాయ పాదరుగమర్చయితుం ప్రపన్నాః శేషాద్రిశేఖర విభో తవ సుప్రభాతం. పంచాననాబ్జభవ షణ్ముఖ వాసవాత్యాః త్రైవిక్రమాదిచరితం విబుధాస్తువంది భాషాపతిః పఠతి వాదరశుద్ధిమారాత్ శేషాద్రిశేఖర విభో తవ సుప్రభాతం. ఈశ ప్రఫుల్ల సరసీరుహరారికేణ పూగత్రుమాది సుమనోహర పాలికానాం ఆవాతి మందమనిలः సహ దివ్యగంధైః శేషాద్రిశేఖర విభో తవ సుప్రభాతం. ఉన్మీల్య నేత్రయుగముత్తమ పంజరస్థాః పాత్రావతిష్ఠకదలీఫలపాయసాని భుక్త్వా సలీలమథకేలిశుకాः పఠంతి శేషాద్రిశేఖర విభో తవ సుప్రభాతం. తంద్రీ ప్రకర్ష మధురస్వనయా విపంచ్యా గాయత్యనంతజనితం తవ నారదోపి భాషాతమగ్రమసకృత్కరచారరమ్యం శేషాద్రిశేఖర విభో తవ సుప్రభాతం. భృంగావళీ చ మకరందరసానువిద్ధ శృంగారగీతనినదైः సహ సేవనాయ నిర్యాత్యుపాంతసరసీకమలోదరేభ్యः శేషాద్రిశేఖర విభో తవ సుప్రభాతం. యోషాగణేన వరదద్ధి విమథ్యమానే ఘోషాలయేషు దధిమంధన తీవ్రఘోషాః రోషాత్కలిం విదధతే గుభశ్చ కుంభాః శేషాద్రిశేఖర విభో తవ సుప్రభాతం. పద్మేశమిత్రశతపత్రగదాళివర్గాः హర్తుం శ్రియం కువలయస్య నిజాంగలక్ష్మ్యా భేరీనినాదమివ బిభ్రతి తీవ్రనాదం శేషాద్రిశేఖర విభో తవ సుప్రభాతం. శ్రీమన్నభీష్టవరదాఖిలలోకబంధో శ్రీ శ్రీనివాస జగదేకదయైక సింధో శ్రీదేవతాగ్రహ భుజాంధర దివ్యమూర్తే శ్రీ వెంకటాచలపతే తవ సుప్రభాతం. శ్రీ స్వామి పుష్కరిణికా నిర్మలాంగాః శ్రేయోర్థినో హరవిరింజితనందనాత్యాః ద్వారే వసంతి వరవేత్ర హతోత్తమాంగాః శ్రీ వెంకటాచలపతే తవ సుప్రభాతం. శ్రీశేషశైలగరుడాచల వెంకటాత్రినారాయణాత్రివృషభాత్రివృషాత్రిముఖ్యాం ఆఖ్యాం వదీయవసతేరనిశం వదంతి శ్రీ వెంకటాచలపతే తవ సుప్రభాతం. సేవాపరాశ్చ కృషానుధర్మ రక్షోంబునాథపవమానధనాధినాథాః బద్ధాంజలి ప్రవిలసన్ శశీర్షదేశాః శ్రీ వెంకటాచలపతే తవ సుప్రభాతం. धाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हजाधिराजाः स्वस्वाधिकारमहिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमपथवाक्पतिकाव्यदौरिस्पर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वत्तासदासजलमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकरणजाकुलतान् लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिराजकदयाधिगुणामृताब्दे देवाधिदेव जगदेक शरण्यमूर्ते श्रीमन्नन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सजह्नजरणागत पारिजात श्रीवेङ्कटानृसिंहवर्णिन् स्वामिन् वरस्वध तपोधन रामचन्द्र शेषां रामयसुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। हेलालवङ्गघनसारसुगन्धितीर्थम् दिव्यं वियत्सरितिहेमघटेषु पूर्णम् धृत्वात्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विगजानि धरोरुहाणि सम्पूरयन्ति निरदैः ककुभो विहङ्गाः श्रीवैष्णवात्तदमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवराः समहर्षयस्ते संवत्सनन्दनमुखास्त्वथयोगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनरवद्यगुणैकसिन्धो संसारसागर समुद्धरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। तीर्थं वृषाचलपतेरिह सुप्रभातम्। ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते कमलाकुजजूजुगुङ्गुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशीलपते सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिलदैवतमहुलिमणे शरणागतवत्सलसारनिधे परिपालय मां ऋषशैलपते। अतिवेलतयातभदुर्विषैरनुवेलकृतैरपराधशतैः भरितं भरितं ऋषशीलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशीलमुदारपतेर्जनताभिमताधिगतानरतात् परदेवतया गदितान् निगमैः कमलादहितान्न परं कलये कलभेणुरवावशगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुखदात् वसुदेव सुदान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते। रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे अवनीतभयागमनीयकरं रजनीकरचारुमुखाम्बुरुहम् रजनीचर राजतमो मिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोहचरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे विना वेङ्कटेशं ननाथो ननाथस्तदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दोर्हदस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना भया दोषान् शेषान् विहितानुहरे क्षमस्व त्वं शेषशीलशिखामणे ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तत्पक्षस्थलनित्यवासरसिकां तत्क्षान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मादनस्थां श्रियं वात्सल्याधिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तरतवत्सल सर्वदेशिन् स्वामिन् सुशील सुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ चरणं प्रपद्ये। आनो पुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यो सदानुभवनेऽपि भवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्यो विकासितमुदित्वरसान्द्ररागसौरभ्य निर्भर सरोरहसां जवार्ताम् सम्यक् विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्र वज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलो भरतत्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ भाग्यैर्महोभिर्विभूतमहेन्द्रनीलौ उद्यन्नखांशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि समधिक्लमबादधानौ कान्ता भवाङ्मनसगोचरसौ कुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनिजानुभावनीलादिदिव्यमहिषीकरवल्लभानाम् हारुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानपद्विधिशिवाधिकिरीटकोटिप्रत्युक्तदीप्तनवरत्नमहः प्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोः पदे परम इत्युदित प्रशंसौ मध्वौत्सैति भोग्यदयाप्युपात्तौ भूयस्तथेति भवानितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाधदत्सदृशसारथिना त्वयैव दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मन्मूर्धिकालियफणे विकटाटवेषु श्रीवेङ्कटात्रितिखरे दरधि श्रुतीनां चित्तेऽप्यनन्यमनसां समाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानहृष्यदवनीतरकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनताः प्रथमावगाह्यो मातुस्तनाविवरिणोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकतयार्त्रदृगञ्जलेन सौम्योपयन्तृमुनिना भमदर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया तदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्या नित्याश्रिता जननवत्यगुणाय तुभ्याम् स्याङ्गिङ्करो वृषगिरीश न जातु मह्यम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटः त्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्य सम्पदा सर्वदेहतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवत्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वभिदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायस्वचरणो पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्या तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। सद्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिनी सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनफलैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सद्कृतायास्तु मङ्गलम्। వచ్చేసిన. வேலை இருக்க. பண்ணது కదా మళ్ళీ. सहस्रधीरुषा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादोऽद्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्भवदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने तस्मात् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाद्यं ग्रीष्म इत्वशरद्धविः सप्तास्यासन्परिधयः त्रिसप्त समिधः कृताः देवायत्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुम् ऐयज्ञं बर्हिणि प्रोक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यम्। पशोगस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः ऋजः सामानि जज्ञिरे छन्दागोधिजज्ञिरे तस्मात् यजुस्तस्माद् अजायत तस्मादश्वा अजायन्त ये केजो भयादतः गावो हजज्ञिरे तस्मात् तस्मात् जाता अजावयः श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोऽद्योः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागो अकल्पयन् वेदाहभेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन् यदास्ति दाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च दस्रः तमेवं विद्वान् अनवृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सजन्ति यत्र पूर्वे ताध्यासन्ति देवाः अध्यसम्भूतः पृथिव्यैरसाद्य विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः आप्त्या अनन्तरायाय सर्वस्तोमोदिरा तममहर्भवति सर्वस्याप्यै सर्वत्यजित्यै सर्वमेव तेनाप्नोति सर्वं जयति। हरिः ஓம். எண்ணெயலைந்த குணங்கும் விளையாடு பொழுதியும் கொண்டு எண்ணெய் புளிப்பழம் கொண்டு இங்கத்தனை போதும் இருந்தேன். வெண்ணெய் அலைந்த குணங்கும் விளையாடு பொழுதியும் கொண்டு எண்ணெய் புளிப்பழம் கொண்டு இங்கத்தனை போதும் இருந்தேன். கண்ணுகளோட செவியில் கட்டெரும்பு பிடித்திட்டால் இன்னமராபரம் சாய்த்தாய் நீ பிறந்த திருவோணம். பேச்சு முளையொன்ன கண்டு விண்ணயம் நில்லாத நெஞ்சம் வாய்த்த மலரத்தில் பூரித்து வைத்தேன். கஞ்சன் புனர்பினில் வந்த கடிய சகடம் உதைத்து மஞ்சளம் செங்கல் நீரின் வாசிகையும் கப்பங்கலந்த சித்துண்டி அக்காரம் பாலில் கலந்து சொப்பில முறையார்கள் சிறுபுறம் எண்ணெய் குடத்தை உருட்டி இளம்பிள்ளை கிள்ளி எழுப்பி கரந்தனத் பாலும் தயிரும் கடைந்துரிமேல் வைத்த எண்ணெய் கண்ணினவாலோலை கட்டி கனிகள் உதிர எரிந்து பூனி தொழுவனில் பொக்கு பொழுதி அலைந்த பொன்மேனி கார்மலிமேனி நிறத்து கண்ணபிரான யுகம் கார்மலிமேனி நிறத்து கண்ணபிரான யுகம் முன்பலாயிராமனந்தன் முதுமலிலங்கவே விட்டு முன்பலாயிராமனந்தன் முதுமலிலங்கவே விட்டு. காடுகளோடு போய் கண்ணுகள் மேய்த்து பரியோடி காடுகளோடு போய் கண்ணுகள் மேய்த்து மறியோடு தின்னார் வென்றங்களுடைய திருநாள் திருவோணமின்னேழு நாள் தின்னார் வெண் சங்குடையாய் திருநாள் திருவோணமுன்னேழு நாள் கண்ணாடி நாளை தொட்டு கண்ணின் பின்போக கோலம் செய்திங்கே இரு. पात्रं दिभक्त्यादिगुणार्णं यतेन्द्रप्रवणं वन्दे रम्यजामातरमुनिं लक्ष्मीनाथमारम्भां नादयामुणमध्यमामस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदां जयरुक्मरुक्मव्यामोहदस्ततिरणाय मेणे अस्मद्गुरोर्भगवतोऽसुदैकसिन्धो रामानुजशरणं प्रपद्ये मातापितरौ श्रीमद्धरङ्ग्रिकुलं प्रणमामि श्रीभक्तिदारकुलशेखर योगिवाहान् மண்டங்குடியன்வர் மாமரையோர் மன்னியசே தொண்டரடைப்படி தொண்டகர மண்டதின தவையால் தண்டரங்க தம்மானை பள்ளிவனார் தம்பிரான் சுகரம் வந்தனைந்தான் கடைரோட கண்ணது காளையம்பொழுதாய் மதுவர் எந்தொழிகிற மாமலரெல்லாம் மாணவர்கள் வந்து வருடம் புகந்தா இரங்கலை தீர்த்தவம் பிடியடமரசம் மத்தியத்தில் அலகடல் போன்றது எங்கம் அரங்கத்தம்மா வந்தனைந்தான் கடைரோட கண்ணது காளையம்பொழுதாய் மதுவர் எந்தொழிகிற மாமலரெல்லாம் மாணவர்கள் வந்து வருடம் புகந்தா இரங்கலை தீர்த்தவம் பிடியடமரசம் மத்தியத்தில் அலகடல் போன்றது எங்கம் அரங்கத்தம்மா மலரணவை கோர்ந்தத குணதேச மரதமிதுவோ இழந்திர மலரணை பள்ளி கொள்ளண்ணம் ஏன் மணி நினைந்த விடத்தனக்கணங்கி அழுங்கி ஆணை நருந்தியர் கடத்தார் எல்லாம் துணியதாரக மின்னல் துறங்கி படரொளி பசத்திரன் படைபதீவனோ பாயிருள கண்ணது பயன்படுத்தி நார வைகரை கோர்ந்தது மாரதமிது ஓடலொழித்து கடத்திகிரியாந்தலக்கை அரங்கத்தமாயர்கள் வேங்குழலோதயம் இடமனை குரலம் ஈட்டியல் சிறகு பரந்தனவையருள் இருந்து நசுரமிட மாமுடி அழ்வியை காத்து அபரதமாட்டி இடதுலையோ அரங்கத்தம்மா பள்ளி அழந்திரளாய் கொட்களம் போம்பொழில்களின் வாய் போயத்தக்கங்கோள் புகுந்தது புலரே கலந்தது குணசேக்கன கடலருவங்களை வண்டு மிளத்திய களம்பலம் கொண்டடின பணிவான அமரர்கள் பூந்தல அதிலம்மா இளங்கர் கோன் வழிபாடு செய்கோ இளம்பெருமான் பள்ளி எழுந்தரளாய் மலரடந்தேரடுபவரோ இறைய வருவதனருமலை எருமவரோ மருவி உமையிலன போலோ மருதரும் மதக்களும் வந்து ஆடலும் பாடலும் தேரும் குமரதண்டம் புகந்தேண்டி அவள்ளம் மரவரணன் கோயில் முன்னிவரோ அரங்கத்தோட்டங்களையோரந்தோ முனிவரும் மருதரும் வந்திவனோ எம்பெருமானுன கோயிலில் விச்சாரர் நோக்க எக்கரம் திருவடி தொழுவான் அந்தரம் பாரடமில்ல மத்திதுவோ அரங்கத்தம்பா வழங்கமான் திகழ் கண்ணாடி முதலாயம் பெருமான் படிமை கலங்காண்டற்கு ஏற்பன வாயில கொண்டோ தோன்றிடம் துளங்கொலி பரப்பி அம்பரதல மேகிதங்கள் பாடினர் கிண்ணரர் கருடர்கள் கந்தர்வர் தாரணர் யக்கர் சித்தராமயங்கட திருவடி தொழுவான் ஆதலியார்க்கு நாளோலக்கமரல் அரங்கத்தம்மா காட்படுத்தாய் பள்ளியிடந்திரளாய் பாடி கொடுத்தால் நற்பாமாலை பூமாலை சோடி கொடுத்தாலே சொல்லு சோடி நாங்கடவா வண்ண. வண்ணமே நல்கு. அருளை திங்கள் மணிநாளால் நீராட பொதுவேர் பொதுவினோடர் சீர் முழுகும் செல்வச் சிறுமேற்கால் கூறுவேல் குடந்துள்ள நந்த கோபன் யசோத இளஞ்சிங்கம் கார்மேனி செங்கன் கதிமதியம் போல் முகத்தான் நாராயணனே நமக்கே பரதருவான் பாரோர் நாளால் நீராட பொதுவேர் பதிவினோடர் சீர் முழுகும் செல்வச் சிறுமேற்கால் கூறுவேல் குடந்துள்ள நந்த கோபன் யசோத இளஞ்சிங்கம் கார்மேனி செங்கன் கதிமதியம் போல் முகத்தான் நாராயணனே நமக்கே பரதருவான் பாரோர் நாமன் நம்பாவைக்கு தையங்கருதுகளோ பார்க்கடல் பையத்தேன் பிரமணிபாடேனை எண்ணோம் பாலன்னோம் நாட்காலே முடியும் செய்யான செய்யோம் திக்குறளை சென்னோதம் ஐயோம் பிச்சயமாந்தனை கை காட்டி உயவாரணி உலகளந்த உத்தமன் பெயர் பாடி நாங்கள் நம்பாவைக்கு சாத்து நீராடினால் திங்கள் நீராடலாம் திங்கள் மும்பாரி பெய்து உங்க பெரும் சென்னல் ஊடகை போதில் பொறிவண்டு கண் படுப்பா தேங்காதே பொக்கிருந்ததே தமிழவத்தி வாங்க குடநரைக்கும் வள்ளல் பெரும்பதற்கள் நீங்காத உலகளந்த உத்தமன் பெயர் பாடி நாங்கள் நம்பாவைக்கு சாத்து நீராடினால் திங்கள் நீராடலாம் திங்கள் மும்பாரி பெய்து உங்க பெரும் சென்னல் ஊடகை பொறிவண்டு கண் படுப்பா தேங்காதே பொக்கிருந்ததே தமிழவத்தி வாங்க குடநரைக்கும் வள்ளல் பெரும்பதற்கள் முதல் உணர்வோம் போல் மிகரத்தே பாடி அந்தோருடை பத்மநாபன் போல் மின்னி வளம்புரி போல் நின்று தாழாதே தாரங்கமத தரவழை போல் வாழவளை நெல் பெய்தா நாங்களும் மார்கள் பரிணே ரமணச்சிரவனே அயர்குலத்தினேல் தோண்டு மணி விளக்கே தயே குழல் விளக்கம் தூயமலர் தூவித்தெழுது வாய்னால் பாடி மனத்தினால் சிந்திக்கா போயவழியும் புதுரவான் என்னிடம் தீரில் தூசாகும் புள்ளரையன் கோயில் வல்ல விളിசங்கன் பேரர் வெங்காட்டிலையோ பிள்ளாயிழந்திராய் பேபிரஞ்சொண்டு கள்ளச்சடங்கிழக்கிளையக்கால வச்சு வெள்ளையிடம் தரியன்ன பேரம் உள்ளம் புகந்து குளிந்தேலோ கேசங்கமானச்சா தங்களது பேதர பேத்திரவங்கேட்டிலையோ பைப்பெண் லேக அதம் பிறப்பங்களப்பக்கை பேர்த்து வதனரங்குடத்த கேட்டிலையோ நாயக பெண் பிள்ளாய் நாராயணன் மூர்த்தி கேசவனை பாடவ் நீ கேட்டு கிடத்தியோ பரந்தனகான் மிக்குள்ள பிள்ளைகளும் போவான் போகின்றாரை போகாமல் காத்து உன்னை கூவான் வந்த பாவை எழுந்திராய் பாடி பறை கொண்டு மாவாய் விழுந்தானை வல்லரை மாட்டியா தேவா தேவனை சின்னம் ஜெயித்தால் அவா உபங்கமலத்துயிலன மேல் கண்மலரும் மான் மகளே மனைக்கதவம் தாழ் திரவாய் மாமீர உலைகளை பேரோ உமையோ அன்னிச்சவிட அனந்தலோ யமப்பெருந்தில் மந்திரப்பட்டாலோ மாமாயன் மாதவன் வைகுந்தரன் மாத்தமந்தாரோ வாசல் திரவாதான் ஆற்றத்துழாய் முடி நாராயணன் நம்மால் போத்த பரிதருணால் கூத்தத்தின் வாய்வேந்த கும்பகன்னடம் தோட்டமுனக்கே பெருந்துயில் தான் தந்தானோ ஆற்றல் அந்துடையாருங்களமே தேற்றவாய்ந்த சத்தார் திருடைய சன்னுதிரச்செய்யம் குத்தமண் இல்லாத கோபலர்தம் பொற்கொடியே புத்திரவள் குலபுணமையிலே போதுராய் தோழிமார் எல்லாரும் வந்து நின் முத்தமகந்த முயல்வண்ணன் பெயர் பாட சித்தாதே பேசாதே செல்வ பெண்டாட்டி நீ எத்த குரங்கம் கண்ணுக்கரங்கே நினைத்து மழவளையே ரெண்டு பால் சோறான நைத்தெல்லம் சேராக்கம் நச்சல் வந்தங்காய் பனைத்தலை வேடனன் வாதல் கடபத்தில் நிலங்காய் கோமானை சத்தா மனத்துக்கு ஞானை பாடவ் நீவாய் திரவாய் நித்தான் எழுந்திராய் தண்ட பேரக்கம் அனைத்தெல்லத்தாரம் அறிந்தேலோர் பாவாய்ந்தானே புல்லாவரக்கனை கிள்ளி கிளந்தானே கேட்டும் பாடை போய் பிள்ளைகள் எல்லாரும் பாவை கிளம்புக்கார் வள்ளிகளந்து வியாழன் உறங்கித்து போதரை கண்ணினாய் உள்ள குளிரா குடந்திரீர் ஆடாதே வல்லை கிடத்தியோ பவானி நன்னாளால் கள்ளந்தவிழ்ந்து கலந்தேலோ தோட்டத்துவாவியோள் செங்கல் நீர் வாழ் நிகழ்ந்தாம்பல் வாய் கூம்பினகான் செங்கல் படை கூற வன்பல் வர்த்தவர் தங்கள் திருக்கோயில் செங்கடுவான் எழுப்பான் வாய் பேசும் நங்காய் எழுந்திராய் நானாதாய் நவுடையாய் எங்கட சக்கரம் ஏந்தம் தலைக்கையன் பங்கைய கண்ணானை பாடையிலோ இன்னும் உறங்குதையோதல் நிலையன் மண் அங்கமேர் போதரையன் நேர் வள்ளை உன்கட்டுரைகள் பண்டையன் வாயிரிதம் வள்ளீர்கள் நீங்களே நானே தானாயுடுவார் உனக்கென்ன வேருடைய எல்லாரும் போந்தாரோ போந்தார் போந்தன்னிக்கொள் வல்லானை கொண்டானை மாத்தானை மாத்தடி கவல்லானை வாயினை பாடையலோ நந்த கோபுரனுடைய கோயில் காப்பானே குடித்தோண்டும் தோரணவாதல் காப்பானே மணிக்கலபம் தாழ் திரவாயாய சிறுமிரோமக்கு மணிவண்ணன் நன்னலே வாய் நேர்ந்தான் தூயமாய் வந்தோம் துரிழப்படுவான் வாயால் முன்ன முன்னம் மாத்தாதே அம்மா நீனே இலக்கோ கோபுரனுடைய கோயில் காப்பானே குடித்தோண்டும் தோரணவாதல் காப்பானே மணிக்கதவம் தாழ் திரவாயாயர் சிறுமிரோமக்கு மாயன் மணிவண்ணன் நன்னலே வாய் நேர்ந்தான் தூயமாய் வந்தோம் துரிழப்படுவான் வாயால் முன்ன முன்னம் மாத்தாதே அம்மா நீனே செய்யும் எம்பெருமான். பரமானந்த கோபாலாயிழந்திராய் கும்பனார்க்கெல்லாம் கொழுந்தே குலவிளக்கே பெருமாட்டிய சோதாயிரம் தோங்கி உலகளந்த உம்பர் கோமானே உறங்காது எழுந்திராய் எம்பகடு செல்வா பலதேவா உம்பியம் நீயம் உலகளோர் தோல்வழி அண்ணந்த கோபாலன் மருமகளேன பெண் நாயகன் தங்கமலங்குலொழிய கிடதரவாய் வந்து எங்கும் கோழி அழைத்த மேல் பல்கால் குலினங்கள் கோவினகான் வந்தாருளையன் மைத்தனன் பெயர் பாட இந்த அமரை கையால் சீரார் வளைவளைப்பா வந்திரவாய் மழுந்தேலோரம் வளைத்தனோடாத தோல் வழி அண்ணந்த கோபாலன் மருமகளேன பெண் நாயகன் தங்கமலங்குலொழிய கிடதரவாய் வந்து எங்கும் கோழி அழைத்தனகான் மேல் பல்கால் குணங்கள் குணங்கான் வந்தாருளையன் மைத்தனன் பெயர் பாட இந்த அமரை கையால் சீரார் விளக்கரிய வளைவளைப்பா கோட்டுக்கால் கட்டில் மேல் மத்தன்ன பஞ்சசயனத்தின் மேலேறி கொத்தளர் பூங்குழல் நப்பின்ன கொங்க மேல் வைத்து கிடந்த மலர் மார்பாவாய் திரவாய் முன்சன் களிகேதுயிரலாய் செப்பமுடையாய் திரளுடையாய் சத்தார்க்கு வெப்பங்குடக்கும் விமலாதுயிரலாய் மகாத்தாதே பால்துரியும் வள்ளல் வரும்பதக்கள் ஆற்றப் படைத்தான் மகனேறி ஊராய் ஊற்றமுடையாய் பெரியாய் சரபிமான பங்கமாய் வந்தரன் பள்ளிக்கட்டில் கீழே தங்கமரப்பார் போல் வந்து தலப்பெய்தோம் கங்கினி வாய் செய்த தாமரை பூக்கோளே மேல் ஒழியாவோ திங்களும் ஆதித்யன விழுந்தார் போல பன்னிரண்டும் கண்ணுங்கள் வாக்குதியல் எங்கள் மேல் ரங்கம் சிறிய திங்கமரி ஒத்தத்தை விளைத்து வெறுமையர் பொங்க எப்பாடும் பேர்ந்ததரே முரணு முழங்க புறப்பட்டு போலே நீ கிடந்துரங்கம் சிறிய திங்கமரி ஒற்றத்தை விளைத்து வெறுமையர் பொங்க எப்பாடும் பேர்ந்ததரே முரணு முழங்க புறப்பட்டு நங்க தன்னிலங்க சத்தாய் திரள் போத்தே பொன்னச்சகடமுதைத்தாய் புகழ் போத்தே கண்ணு குணிலாயிருந்தாய் கடல் போத்தே தன்னங்க தன்னிலங்க சத்தாய் திரள் போத்தே பொன்னச்சகடமுதைத்தாய் புகழ் போத்தே கண்ணு குணிலாயிருந்தாய் பிறந்தே ஓரிரவல் உரத்தி மகனாய் உழைத்து வளராதரிக்கிலா நாயல் தாந்தி நினைந்த கருத்தை பிழைப்பித்து மார்களை நீராடுவான் மலையார் சேவனைகள் வேண்டும் கேட்டியால் நலத்தை எல்லாம் நடுங்க முழல்வனா பரண வண்ணத்துன் சேர் கோவிந்தா உந்தன்னை பாடு பறை கொண்டு யாம் பரிசம்மானம் நாடு புகழும் பரிசினால் நன்னாக சுடகமே தோள் வளையே தோடே செவிப்பு சேர் கோவிந்தா உந்தன்னை பாடு பறை கொண்டு யாம் பரிசம்மானம் நாடு புகழும் பரிசினால் நன்னாக சுடகமே தோள் வளையே தோடே செவிப்பு காணம் சேர்ந்துண்போம் அறிவொன்னுமில்லாதாய் குளத்து உந்தன்னை பிறவி பெருந்தனை புண்ணியம் யாமுடையோம் குறையொன்னுமில்லாத கோவிந்தா காணம் சேர்ந்துண்போம் அறிவொன்னுமில்லாதாய் குளத்து உந்தன்னை பிறவி பெருந்தனை புண்ணியம் யாமுடையோம் குறையொன்னுமில்லாத கோவிந்தா தன்னை சிறுபேரை தரவும் சீர்வேளாவே Thank you. नित्याय निर्वत्याय नित्यानन्दात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलं सर्वभूते सर्वशक्तये सर्वशेषिणे सर्वायुषे परस्मै ब्रह्मणे पूर्णकामाय परमात्मने चक्रदायास्तु मङ्गलम्। अग्निमेले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमं। हरिः ॐ हरिः ॐ। ईशेर्तोर्जयत्वा वायवस्थो वायवस्थदेवो वस्सविता प्रार्पयधु श्रेष्ठतमाय कर्मणे। हरिः ॐ हरिः ॐ। अग्नायाहि वेदये गृह्णानो हव्यधादये निहोदाशस्ति परीक्षे। हरिः ॐ हरिः ॐ। सन्नो देवीरभिष्टय आपो भवन्तु पीतये शृङ्गोरभिस्रवन्तु नः। हरिः ॐ हरिः ॐ। ओमित्यग्रे व्याहरेत् नम यदि पश्यात् नारायणायेत्युपरिष्ठात् ओमित्येकाक्षरं नम यदि द्वे अक्षरे नारायणायेति पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं योगवै नारायणस्याष्टाक्षरं पदमध्येति अणवब्रुवः सर्वमायुरेति ददे प्राजापत्यं रायट्पोढङ्गौपत्यं ततो मृधत्वमश्नुते ततो मृधत्वमश्नुत इति एवं वेद यत्तुपनिषद् अथ कर्माण्याचाराद्यानि गृह्यन्ते उदकेन पूर्वपक्षाः पुण्याकेशिकार्याणि यज्ञोपवेदिना अप्रदक्षिणम् इच्छामोहि महाभागं रघुवीरं महाबलं गजेन मगतायान्तं रामं चत्रावृताननं तं दृष्ट्वा शत्रुहन्तारं मकर्षीणां सुखाभगं बभूवकृष्टा वैदेही भर्तारं परिजस्वजे सर्वलोकशरण्याय राघवाय महात्मने निवेदयतु मां क्षिप्रं विभीषणमुपस्थितं तासामाविरभूः सौरिस्मयमाणमुखाम्बुजः पीताम्बरधरस्रग्वी साक्षान् मन्मथमन्मथः वैकुण्ठे परे लोके श्रियासार्थं जगत्पतिः आस्ते विष्णुरचिन्त्यात्मा भक्तेर्भागवतैः सह ज्योतिंसि विष्णुर्भुवनानि विष्णुर्वनानि विष्णुर्गिरयो दिशस्य अद्य समुद्राश्च जगेव सर्वं यदस्ति यं नास्ति च विप्रवर्य मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे रमया सगमोदते वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति नमस्तस्मै वराहाय लीलयोद्धरदेमहे कुरमद्य यदो यस्य मेरुकणगणायते फाल्गुणे मासि पूर्णायाम् उत्तरक्षयन्तु वासरे। गोविन्दराजो भगवान् प्रादुरासीन् महामुने पद्मापद्मसरो मध्ये प्रसन्नवदने क्षण प्रादुरासीत् जगन्नाथं पश्यन्ति प्रियदर्शन भोगिराजगिरिं गत्वा स्वामि पुष्करिणी तटे रमते रमयैकान्ते रमणीये श्रियपतिः சன்னால் குடையாம் இருந்தால் சிங்காதனமாம் நின்னால் மறுபடியாம் நீள்கடலுள் என்னும் புனையாமணி விளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்க்கரவு சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மறுபடியாம் நீள்கடலுள் என்னும் புனையாமணி விளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்க்கரவு கதா புனঃசங்கரதாங்ககல்பகத்வஜாரவிந்தாங்குஷவஜ்ரலாஞ்சனம் த்ரிவிக்ரமத்வச்சரணாம்புஜத்வயமதீயமூர்धाனமலங்கரிஷ்யதி. ஓம் அகிலபுவனஜன்மஸ்தேம விணத விவிதபூதவ்ராதரக்ஷைகதீக்ஷே ஸ்ருதிசிரசி விதீப்தே பிரமணி ஸ்ரீனிவாசே भवतु मम परस्मिन् सेमुषी भक्तिरूपा परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे. श्रीमाधवाङ्घ्रिजलजत्वय नित्यसेवा प्रेमाभिलाषय पराङ्कुशपादभक्तं कामादिदोषकरमात्मपदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूर्धना. चरणमुपगदानां मानवानां सुराणाम् अभयवरदमीशं सच्चिदानन्दरूपं दिनकरशतकोटिप्रज्ञकोटीररत्नं द्विधिललितपदाब्जं भावये श्रीनिवासम्. आदिदेव जगन्नाथ पुराणपुरुषोत्तम अनन्तदेव देवेश नमस्ते गरुडध्वज. श्रीनगर्यां महापुर्यां ताम्रपर्णुत्तरे तटे तिन्त्रिणीमूलधाम्ने श्रीषड्गोपाय मङ्गलम्. विश्वराजित वेङ्कटेश वरद श्रीमन्दयावारिधे स्वामिन्नद्भुतचर्यभागममिदं पञ्चाङ्गमाकर्ण्यतां सोमुख्यात् भवतीय सन्निधि भवं यः शृण्वतां देहिनाम् आरोग्यादिममोघसम्पदुदये कुर्वन्तु सर्वे ग्रहाः. अद्योदय शृणुधमाहर्ताण्डमण्डलोदयादि स्वस्ति श्रीचान्द्रमाणेन श्रीक्रोधिनाम संवत्सरः उत्तरायणे शिशिर ऋतुः माघमासः ఆంగ్ల సంవత్సరం 2025 నేడు ఫిబ్రవరి నెల 3వ తేదీ తై నెల 21వ తేదీ సోమవారము పంచమి 8:43 రేవతి నక్షత్రము 49:45 సిద్ధినామయోగము 7:3 బాళువకరణము 8:43 వసంత పంచమి ప్రయాగ్రాజ్ కుంభమేళ 22వ రోజు ఉత్సవర్ల విశేష ఊంజల్ సేవ వైభవము భోగ్యం 1:34 కాళే వర్షతు పర్జన్య పృథివీ సస్యజాలినే తేషోగ్యం క్షోపరహితో బ్రాహ్మణా సంతు నిర్భయాః. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మగీమగీషాః. గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం. లోకాः సమస్తాः సుఖినో భవంతు. त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम वासुदेवाय नमः ओम संकर्षणाय नमः ओम प्रद्युम्नाय नमः ओम निरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्री वेंकटेशाय नमः ओम विरूपाक्षाय नमः ओम विश्वेशाय नमः ओम विश्वभावनाय नमः ओम विश्वसृजे नमः ओम विश्वसम्मत्रे नमः ओम विश्वप्राणाय नमः ओम ओम शेषाद्रिनिलयाय नमः ओम अशेष भक्त दुख प्रणाशनाय नमः ओम शेषस्तुत्याय नमः ओम शेषसागिने नमः ओम विशेषज्ञाय नमः ओम विभवे नमः ओम स्वभुवे नमः ओम विष्णवे नमः ओम जिष्णवे नमः ओम वर्धिष्णवे नमः ओम उत्सगिष्णवे नमः ओम सगिष्णुकाय नमः ओम भ्राजिष्णवे नमः ओम ग्रजिष्णवे नमः ओम वर्तिष्णवे नमः ओम भरिष्णुकाय नमः ओम कालयन्त्रे नमः ओम कालगोत्रे नमः ओम कालाय नमः ओम कालान्तकाय नमः ओम अखिलाय नमः ओम कालगम्याय नमः ओम कालकण्ठवन्ध्याय नमः ओम कालकलेश्वराय नमः ओम संभवे नमः ओम स्वयंभुवे नमः ओम अम्भोजनाभये नमः ओम स्तंभिदवारिधये नमः ओम अम्भोधिनन्दिने जानये नमः ओम शोणाम्भोजपदप्रभाय नमः ओम कम्बुग्रीवाय नमः ओम संबरारि रूपाय नमः ओम संबरजक्षणाय नमः ओम बिंबाधराय नमः ओम बिंबरूपिणे नमः ओम प्रतिबिंबक्रियादिगाय नमः ओम गुणवते नमः ओम गुणगम्याय नमः ओम गुणातीताय नमः ओम गुणप्रियाय नमः ओम दुर्गुणध्वंसकृते नमः ओम सर्वसुगुणाय नमः ओम गुणभासकाय नमः ओम परेशाय नमः ओम परमात्मने नमः ओम परस्मै ज्योतिषे नमः ओम परायै गतये नमः ओम परस्मै पदाय नमः ओम यद्वाससे नमः ओम पारंपर्यशुभप्रदाय नमः ओम ब्रह्माण्डगर्भाय नमः ओम ब्रह्मण्याय नमः ओम ब्रह्मसृजे नमः ओम ब्रह्मबोधिदाय नमः ओम ब्रह्मस्तुत्याय नमः ओम ब्रह्मवादिने नमः ओम ब्रह्मचर्यपरायणाय नमः ओम सत्यव्रतार्थसन्तुष्टाय नमः ओम सत्यरूपिणे नमः ओम झषाङ्गवते नमः ओम सोमकप्राणहारिणे नमः ओम आणिदाम्नाय नमः ओम अब्धिसञ्जराय नमः ओम देवासुरवरस्तुत्याय नमः ओम पदन्मन्दरधारकाय नमः ओम धन्वन्तरगे नमः ओम कच्छपाङ्गाय नमः ओम पयोनिधिविमन्तकाय नमः ओम अमरामृतसन्धात्रे नमः ओम धृतसम्मोगिनी वपुषे नमः ओम हरमोहकमायाविने नमः ओम रक्षसन्दोकभञ्जनाय नमः ओम हिरण्याक्षविदारिणे नमः ओम यज्ञाय नमः ओम यज्ञविभावनाय नमः ओम यज्ञयोर्वेसमुद्धत्रे नमः ओम लीलाक्रोडाय नमः ओम प्रतापवते नमः ओम दण्डकासुरविध्वंसिने नमः ओम वक्रदंष्ट्राय नमः ओम क्षमाधराय नमः ओम गन्धर्वशापकरणाय नमः ओम पुण्यगन्धाय नमः ओम चक्षणाय नमः ओम कराळवक्त्राय नमः ओम सोमार्कनेत्राय नमः ओम षड्गुणवैभवाय नमः ओम श्वेतघोणिने नमः ओम घूर्णिदभ्रुवे नमः ओम घुर्घुरध्वनिविभ्रमाय नमः ओम द्राघीयसे नमः ओम नीलकेशिने नमः ओम जाग्रदम्बुजलोचनाय नमः ओम घृणावते नमः ओम घृणिसम्मोगाय नमः ओम महाकालाग्निदीधितये नमः ओम ज्वालाकराळवदनाय नमः ओम महोल्काकुलवीक्षणाय नमः ओम शटानिर्भिन्नमेघौगाय नमः ओम दंष्ट्रारुक्व्याप्तदिक्तडाय नमः ओम उच्छ्वासाकृष्टभूतेशाय नमः ओम निःश्वासत्यक्तविश्वसृजे नमः ओम अन्तर्प्रमज्जगद्गर्भाय नमः ओम अनन्ताय नमः ओम ब्रह्मकपालकृते नमः ओम उग्राय नमः ओम वीराय नमः ओम महाविष्णवे नमः ओम ज्वलनाय नमः ओम सर्वतोमुखाय नमः ओम नृसिंहाय नमः ओम भीषणाय नमः ओम भद्राय नमः ओम मृत्युमृत्यवे नमः ओम सनातनाय नमः ओम सभास्तंभ भोद्भवाय नमः ओम भीमाय नमः ओम शिरोमालिने नमः ओम महेश्वराय नमः ओम द्वादशादित्यचूडालाय नमः ओम कल्पधूमशटाच्छवके नमः ओम हिरण्यकोरस्थलभिन्नकाय नमः ओम सिंहमुखाय नमः ओम अनघाय नमः ओम प्रह्लादवरदाय नमः ओम धीमते नमः ओम भक्तसङ्घप्रतिष्ठिताय नमः ओम ब्रह्मरुद्रादिसंसेव्याय नमः ओम सिद्धसाध्यप्रपूजिताय नमः ओम लक्ष्मी नृसिंहाय नमः ओम ओम देवेशाय नमः ओम ज्वाला जिह्वान्त्रमालिकाय नमः ओम खड्गिने नमः ओम खेटिने नमः ओम महेश्वासिने नमः ओम कपालिने नमः ओम मुशलिने नमः ओम हलिने नमः ओम पाशिने नमः ओम शूलिने नमः ओम महाभागवे नमः ओम ज्वरघ्नाय नमः ओम रोगलुण्ठकाय नमः ओम मौञ्जुजे नमः ओम छात्रकाय नमः ओम दण्डिने नमः ओम कृष्णाजिनधराय नमः ओम वटवे नमः ओम अधीतवेदाय नमः ओम वेदान्तोद्धारकाय नमः ओम ब्रह्मणैष्ठिकाय नमः ओम हीनशयनप्रीताय नमः ओम आदितेजाय नमः ओम अनघाय नमः ओम हरये नमः ओम संवित्प्रियाय नमः ओम सामवेद्याय नमः ओम बलिवेष्मप्रतिष्ठिताय नमः ओम बलिक्षालितपादाब्जाय नमः ओम विद्यावलिविमानिताय नमः ओम त्रिपादभूमिस्वीकर्त्रे नमः ओम विश्वरूपप्रदर्शकाय नमः ओम धृतत्रिविक्रमाय नमः ओम स्वाङ्घ्रीनखभिन्नाण्डकर्पराय नमः ओम पज्जातवाग्निधारापवित्रजगत्रियाय नमः ओम विधिसम्मानिताय नमः ओम पुण्याय नमः ओम दैत्ययोर्द्रे नमः ओम जयोर्जिताय नमः ओम सुरराज्यप्रदाय नमः ओम शुक्रमदहृदय नमः ओम सुखतीश्वराय नमः ओम जामदग्न्याय नमः ओम कुठारिणे नमः ओम कार्तवीर्यविदारणाय नमः ओम रेणुकायाशिरोहारिणे नमः ओम दुष्टक्षत्रियमर्दनाय नमः ओम वर्चस्विने नमः ओम दानशीलाय नमः ओम धनुष्मते नमः ओम ब्रह्मवित्तमाय नमः ओम अत्युदग्राय नमः ओम समग्राय नमः ओम नक्रोधाय नमः ओम दुष्टनिग्रहाय नमः ओम रविवंशसमुद्भूताय नमः ओम राघवाय नमः ओम भरताग्रजाय नमः ओम कौसल्यातनयाय नमः ओम रामाय नमः ओम विश्वामित्रप्रियङ्कराय नमः ओम ताटकारये नमः ओम सुभागुग्नाय नमः ओम बलादिबलमन्त्रवते नमः ओम अहल्यासापविच्छेदिने नमः ओम प्रविष्टजनकालयाय नमः ओम स्वयंवरसभासंस्थाय नमः ओम ईशसापप्रभञ्जनाय नमः ओम जानकीपरिणेत्रे नमः ओम जनकाधीशसंस्तुताय नमः ओम जमदग्निधनुजातयोर्द्रे नमः ओम अयोध्याधिपाग्रण्ये नमः ओम पितृवाक्यप्रतिपालाय नमः ओम त्यक्तराज्याय नमः ओम सलक्ष्मणाय नमः ओम ससीताय नमः ओम चित्रकूटस्थाय नमः ओम भरताकितराज्यकाय नमः ओम काकदर्पप्रहर्त्रे नमः ओम दण्डकारण्यवासकाय नमः ओम पञ्चवटीविहारिणे नमः ओम स्वधर्मपरिपोषकाय नमः ओम विराधग्ने नमः ओम अगस्त्यमुख्यमुनिसम्मानिताय नमः ओम पुंसे नमः ओम इन्द्रशापधराय नमः ओम खड्गधराय नमः ओम अक्षयसायकाय नमः ओम करान्तकाय नमः ओम दूषणारके नमः ओम त्रिशिरस्कर्पवे नमः ओम वृषाय नमः ओम शूर्पणखानासाच्चैत्रे नमः ओम वल्कलधारकाय नमः ओम जटावते नमः ओम पर्णशालास्ताय नमः ओम हरीचबलमत्तकाय नमः ओम पक्षिराट्कृतसंवादाय नमः ओम रवितेजसे नमः ओम महाबलाय नमः ओम सबर्यानीतफलभुजे नमः ओम हनुमत्परितोषिताय नमः ओम सुग्रीवाभयदाय नमः ओम दैत्यकाय क्षेपणभासुराय नमः ओम सप्तशालसमुच्छेत्रे नमः ओम मालिहृते नमः ओम कपिसंवृताय नमः ओम वायुसूनकृता सेवाय नमः ओम त्यक्तपम्पाय नमः ओम कुशासनाय नमः ओम उदन्वत्तिरगाय नमः ओम सूराय नमः ओम विभीषणवरप्रदाय नमः ओम सेतुकृते नमः ओम दैत्यग्ने नमः ओम प्राप्तलङ्काय नमः ओम अलङ्कारवते नमः ओम अधिकाय शिरक्षेत्रे नमः ओम कुम्भकर्णविभेदनाय नमः ओम दशकण्ठशिरोध्वंसिने नमः ओम जाम्बवत्प्रमुखावृताय नमः ओम जानकीशाय नमः ओम सुराध्यक्षाय नमः ओम साकेदेशाय नमः ओम पुरातनाय नमः ओम पुण्यश्लोकाय नमः ओम वेदवेद्याय नमः ओम स्वामितीर्थनिवासकाय नमः ओम लक्ष्मीसरकेळिलोलाय नमः ओम लक्ष्मीसाय नमः ओम लोकरक्षकाय नमः ओम देवकीगर्भसम्भूताय नमः ओम यशोदेक्षणलालिताय नमः ओम वसुदेवकृतस्तोत्राय नमः ओम नन्दगोपमनोहराय नमः ओम चतुर्भुजाय नमः ओम कोमलाङ्गाय नमः ओम गदावते नमः ॐ नीलकुन्तलाय नमः ॐ पुतनाप्राणसंहर्त्रे नमः ॐ तृणावर्तवनासनाय नमः ॐ गर्गारोपितनामाङ्काय नमः ॐ वासुदेवाय नमः ॐ अधोक्षजाय नमः ॐ गोपिकास्तन्यपायिने नमः ॐ बलभद्रानुजाय नमः ॐ अच्युताय नमः ॐ मय्याघ्रणकभूषाय नमः ॐ वत्सजिते नमः ॐ वत्सवर्धनाय नमः ॐ क्षीरसारासनरताय नमः ॐ दधिभाण्डप्रमर्तनाय नमः ॐ नवनीतापहर्त्रे नमः ॐ नीलनीरदभासुराय नमः ॐ अभीरधष्टदौर्जन्याय नमः ॐ नीलपद्मनिभाणनाय नमः ॐ मातृदर्शितविश्वास्याय नमः ॐ मुलूखलनिबन्धनाय नमः ॐ नलकूपरसापान्ताय नमः ॐ गोधूलीचुरिदाङ्गकाय नमः ॐ गोसङ्घरक्षकाय नमः ॐ श्रीजाय नमः ॐ बृन्दारण्यनिवासकाय नमः ॐ वत्सान्तकाय नमः ॐ भखद्वेषिणे नमः ॐ दैत्याम्बुदमहानिलाय नमः ॐ महाचकरचण्डाग्रये नमः ॐ शकटप्राणकण्टकाय नमः ॐ इन्द्रसेव्याय नमः ॐ पुण्यगात्राय नमः ॐ करजिते नमः ॐ चण्डदीधितये नमः ॐ ताळपक्वपलाशिने नमः ॐ काळीयपणिदर्पज्ञे नमः ॐ नागपत्नीस्तुतिप्रीताय नमः ॐ प्रलम्बासुरखण्डनाय नमः ॐ दावाग्निबलहारिणे नमः ॐ फलहारिणे नमः ॐ गदाग्रजाय नमः ॐ गोपाङ्गणाचलचोराय नमः ॐ पाथोलीलाविशारदाय नमः ॐ वंशगाणप्रवीणाय नमः ॐ गोपीहस्ताम्बुजार्चिताय नमः ॐ मुनिपत्न्याहृदाघाराय नमः ॐ मुनिश्रेष्ठाय नमः ॐ मुनिप्रियाय नमः ॐ गोवर्धनात्रिसन्धत्रे नमः ॐ सङ्क्रन्दनतमोपकाय नमः ॐ चतुर्ध्यानविलासिने नमः ॐ रासक्रीडापरायणाय नमः ॐ वरुणाभ्यर्चिताय नमः ॐ गोपीप्रार्थिताय नमः ॐ पुरुषोत्तमाय नमः ॐ अक्रूरस्तुतिसम्प्रीताय नमः ॐ कुब्जाय वनदायकाय नमः ॐ मुष्टिघोरप्रकारिणे नमः ॐ चाणूरोदरधारणाय नमः ॐ मल्लयुद्धाग्रगण्याय नमः ॐ पितृबन्धनमोचकाय नमः ॐ मत्तमातङ्गपञ्चास्याय नमः ॐ कंसग्रीवाणिकृन्दनाय नमः ॐ उग्रसेनप्रतिष्ठात्रे नमः ॐ रत्नसिंहासनस्थिताय नमः ॐ कालनेमिखलद्वेषिणे नमः ॐ मुचुकुन्दवरप्रदाय नमः ॐ साल्वसेवितदुर्धर्षराजत्मयनिवारणाय नमः ॐ रुक्मीगर्वापकारिणे नमः ॐ रुक्मिणीनयनोत्सवाय नमः ॐ प्रद्युम्नजनकाय नमः ॐ कामिने नमः ॐ प्रद्युम्नाय नमः ॐ द्वारकाधिपाय नमः ॐ मन्यागत्रे नमः ॐ महामायाय नमः ॐ जाम्बवत्कृतशङ्कराय नमः ॐ जाम्बूनदाम्बरधराय नमः ॐ गम्याय नमः ॐ जाम्बवती विभवे नमः ॐ कालिन्दीप्तिदारामकैलये नमः ॐ गुञ्जावतंसकाय नमः ॐ मन्दारसुमणो भास्वते नमः ॐ शशीशाभीष्टदायकाय नमः ॐ चत्राजिन्मानसोल्लासिने नमः ॐ सत्याजानये नमः ॐ सुभावगाय नमः ॐ सतधर्मकराय नमः ॐ सिद्धाय नमः ॐ पाण्डवप्रियगोत्सवाय नमः ॐ भद्रप्रियाय नमः ॐ सुभद्रायाभ्रार्त्रे नमः ॐ नाग्नजिति विभवे नमः ॐ किरीटकुण्डलधराय नमः ॐ कल्पपल्लवलालिताय नमः ॐ भैष्मी प्रणयभाषावते नमः ॐ मित्रविन्दाधिपाय नमः ॐ अभयाय नमः ॐ स्वमूर्तिकेळि सम्प्रीताय नमः ॐ लक्ष्मणोदारमानसाय नमः ॐ प्राग्ज्योतिषाधिपध्वंसिने नमः ॐ तत्सैन्यान्तकराय नमः ॐ अमृताय नमः ॐ भूमिस्तुताय नमः ॐ भूरिभोगाय नमः ॐ भूषणाम्बरसंयुताय नमः ॐ बहुरामाकृताक्लाताय नमः ॐ गन्धमाल्यानुलेपनाय नमः ॐ नारदादृष्टचरिताय नमः ॐ देवेशाय नमः ॐ विश्वराजे नमः ॐ गुरवे नमः ॐ बाणबागुविदारकाय नमः ॐ तापज्वरविनाशकाय नमः ॐ उषोद्धर्षयित्रे नमः ॐ अव्यक्ताय नमः ॐ शिववाक्तुष्टमानसाय नमः ॐ महेशज्वरसंस्तुत्याय नमः ॐ शीतज्वरभयान्तकाय नमः ॐ निर्गराजोद्धारकाय नमः ॐ पौण्ड्रकादिवधोत्यदाय नमः ॐ विविधारिचलोद्विग्नब्राह्मणेषु दयापराय नमः ॐ जरासन्धबलद्वेषिणे नमः ॐ केशिदैत्यभयङ्कराय नमः ॐ चक्रिणे नमः। नमः ॐ चैत्यान्तकाय नमः ॐ सभ्याय नमः ॐ राजबन्धविमोचकाय नमः ॐ राजसूयकविर्भोक्त्रे नमः ॐ स्निग्धाङ्गाय नमः ॐ शुभलक्षणाय नमः ॐ धानाभक्षणसम्प्रीताय नमः ॐ कुचलाभीष्टदायकाय नमः ॐ चत्वादिगुणगम्भीराय नमः ॐ द्रौपदीमानरक्षकाय नमः ॐ भीष्मध्येयाय नमः ॐ भक्तवश्याय नमः ॐ भीमपूज्याय नमः ॐ दयानिधये नमः ॐ दन्तवक्त्रशिरक्षेत्रे नमः ॐ कृष्णाय नमः ॐ कृष्णासखाय नमः ॐ स्वराजे नमः ॐ वैजयन्ती प्रमोदिने नमः ॐ बर्हिबर्गविभूषणाय नमः ॐ पार्थकौरवसन्धानकारिणे नमः ॐ दुःशासनान्तकारिणे नमः ॐ बुद्धाय नमः ॐ विशुद्धाय नमः ॐ सर्वज्ञाय नमः ॐ क्रतुहिंसाविनिन्तकाय नमः ॐ त्रिपुरस्त्रीमाणभङ्गाय नमः ॐ सर्वशास्त्रविशारदाय नमः ॐ निर्विकाराय नमः ॐ निर्ममाय नमः ॐ निराभासाय नमः ॐ निरामयाय नमः ॐ जगन्मोगधर्मिणे नमः ॐ दिक्वस्त्राय नमः ॐ दिक्पदीश्वराय नमः ॐ कल्किने नमः ॐ म्लेच्छप्रगत्रे नमः ॐ दुष्टनिग्रहकारकाय नमः ॐ धर्मप्रतिष्ठाकारिणे नमः ॐ चातुर्वर्ण्यविभागकृते नमः ॐ युगान्तकाय नमः ॐ युगाक्रान्ताय नमः ॐ युगकृते नमः ॐ युगभासकाय नमः ॐ कामार्गे नमः ॐ कामकारिणे नमः ॐ निष्कामाय नमः ॐ कामितार्थताय नमः ॐ चवितुर्वरेण्याय भर्गजे नमः ॐ शार्ङ्गिने नमः ॐ वैकुण्ठमन्दिराय नमः ॐ हयग्रीवाय नमः ॐ कैडभारगे नमः ॐ ग्राहज्ञाय नमः ॐ गजरक्षकाय नमः ॐ सर्वसंशयविच्छेत्रे नमः ॐ सर्वभक्तसमुत्सुकाय नमः ॐ कपर्दिने नमः ॐ कामहारिणे नमः ॐ कलागे नमः ॐ काष्ठागे नमः ॐ स्मृतगे नमः ॐ धृतगे नमः ॐ अनादगे नमः ॐ अप्रमेयौजसे नमः ॐ प्रधानाय नमः ॐ सन्निरूपकाय नमः ॐ निर्लेपाय नमः ॐ निष्पृगाय नमः ॐ असङ्गाय नमः ॐ निर्भयाय नमः ॐ नीतिपारकाय नमः ॐ निष्प्रेष्याय नमः ॐ निष्क्रियाय नमः ॐ शान्ताय नमः ॐ निष्प्रपञ्चाय नमः ॐ निधये नमः ॐ नयाय नमः ॐ कर्मिणे नमः ॐ अकर्मिणे नमः ॐ विकर्मिणे नमः ॐ कर्मेप्सवे नमः ॐ कर्मभावनाय नमः ॐ कर्माङ्गाय नमः ॐ कर्मविन्यासाय नमः ॐ महाकर्मिणे नमः ॐ महाव्रतिने नमः ॐ कर्मभुजे नमः ॐ कर्मफलदाय नमः ॐ कर्मेशाय नमः ॐ कर्मनिग्रहाय नमः ॐ नराय नमः ॐ नारायणाय नमः ॐ दान्ताय नमः ॐ कपिलाय नमः ॐ कामदाय नमः ॐ शुचये नमः ॐ दत्रे नमः ॐ जप्त्रे नमः ॐ अक्षमालावते नमः ॐ गन्त्रे नमः ॐ नेत्रे नमः ॐ लयाय नमः ॐ गतये नमः ॐ शिष्टाय नमः ॐ द्रष्ट्रे नमः ॐ रिपुद्वेष्ट्रे नमः ॐ रोष्ट्रे नमः ॐ वेष्ट्रे नमः ॐ महानटाय नमः ॐ रोद्रे नमः ॐ पोत्रे नमः ॐ महायोद्रे नमः ॐ श्रद्धावते नमः ॐ सत्यधिये नमः ॐ शुभाय नमः ॐ मन्त्रिणे नमः ॐ मन्त्राय नमः ॐ मन्त्रगम्याय नमः ॐ मन्त्रकृते नमः ॐ परमन्त्रहृते नमः ॐ मन्त्रभृते नमः ॐ मन्त्रफलदाय नमः ॐ मन्त्रेशाय नमः ॐ मन्त्रविग्रहाय नमः ॐ मन्त्राङ्गाय नमः ॐ मन्त्रविन्यासाय नमः ॐ महामन्त्राय नमः ॐ महा क्रमाय नमः ॐ स्थिरधिगे नमः ॐ स्थिरविज्ञानाय नमः ॐ स्थिरप्रज्ञानाय नमः ॐ स्थिरासनाय नमः ॐ स्थिरयोगाय नमः ॐ स्थिराधाराय नमः ॐ स्थिरमार्गाय नमः ॐ स्थिरागमाय नमः ॐ निःश्रेयसाय नमः ॐ निरीगाय नमः ॐ अग्नये नमः ॐ निरवद्याय नमः ॐ निरञ्जनाय नमः ॐ निर्वैराय नमः ॐ निरहङ्काराय नमः ॐ निर्दम्भाय नमः ॐ निरसूयकाय नमः ॐ अनन्ताय नमः ॐ अनन्तभागुरवे नमः ॐ अनन्ताङ्घ्रिये नमः ॐ अनन्तदृशे नमः ॐ अनन्तवक्त्राय नमः ॐ अनन्ताङ्गाय नमः ॐ अनन्तरूपाय नमः ॐ अनन्तकृते नमः ॐ ऊर्ध्वरेतसे नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ ऊर्ध्वमूर्धने नमः ॐ ऊर्ध्वशाखकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वार्ध्वदक्षिणे नमः ॐ ऊर्ध्वज्वालाय नमः नमः ॐ निराकुलाय नमः ॐ बीजाय नमः ॐ बीजप्रदाय नमः ॐ नित्याय नमः ॐ निदानाय नमः ॐ निष्कृतके नमः ॐ कृतिने नमः ॐ हते नमः ॐ मणीयसे नमः ॐ गरिम्णे नमः ॐ सुषमाय नमः ॐ चित्रमालिकाय नमः ॐ नभस्पृशे नमः ॐ नभसो ज्योतिषे नमः ॐ नभस्वते नमः ॐ निर्नभसे नमः ॐ नभसे नमः ॐ अभवे नमः ॐ विभवे नमः ॐ प्रभवे नमः ॐ संभवे नमः ॐ महीयसे नमः ॐ भूर्भुवा कृतके नमः ॐ महानन्दाय नमः ॐ महाशूराय नमः ॐ महोराशये नमः ॐ महोत्सवाय नमः ॐ महाक्रोधाय नमः ॐ महाज्वालाय नमः ॐ महाशान्ताय नमः ॐ महागुणाय नमः ॐ सत्यव्रताय नमः ॐ सत्यपराय नमः ॐ सत्यसन्धाय नमः ॐ सताङ्गदगे नमः ॐ सत्येशाय नमः ॐ सत्यसङ्कल्पाय नमः ॐ सत्यचारित्रलक्षणाय नमः ॐ अन्तःसराय नमः ॐ अन्तरात्मने नमः ॐ परमात्मने नमः ॐ चिदात्मने नमः ॐ रोचनाय नमः ॐ रोचमानाय नमः ॐ साक्षिणे नमः ॐ शौर्याय नमः ॐ जनार्दनाय नमः ॐ मुकुन्दाय नमः ॐ नन्दनिष्पन्दाय नमः ॐ स्वर्णबिन्दवे नमः ॐ पुरन्दराय नमः ॐ अरिन्दमाय नमः ॐ सुमन्दाय नमः ॐ कुन्दमन्दारहासवते नमः ॐ चन्दनारूढचण्डाङ्गाय नमः ॐ आनन्दिने नमः ॐ नन्दनन्दनाय नमः ॐ अनसूयानन्दनाय नमः ॐ अत्रिनेत्रानन्द ॐ चन्द्रभासकाय नमः ॐ उपेन्द्राय नमः ॐ इन्द्रराजाय नमः ॐ वागीन्द्राय नमः ॐ चन्द्रलो नमः ॐ प्रतीचे नमः ॐ पराचे नमः ॐ परस्मै धाम्ने नमः ॐ परमार्थाय नमः ॐ परात्पराय नमः ॐ अपारवाचे नमः ॐ पारगामिने नमः ॐ पारावाराय नमः ॐ परावराय नमः ॐ सहस्वते नमः ॐ अर्थदात्रे नमः ॐ सहनाय नमः ॐ सागसिने नमः ॐ जैने नमः ॐ तेजस्विने नमः ॐ वायुविशिगिने नमः ॐ तपस्विने नमः ॐ तापसोत्तमाय नमः ॐ ऐश्वर्योद्भूतिकृते नमः ॐ भूतके नमः ॐ ऐश्वर्याङ्गखलापवते नमः ॐ अम्भोधिशायिने नमः ॐ भगवते नमः ॐ सर्वज्ञाय नमः ॐ सामपारगाय नमः ॐ महायोगिने नमः ॐ महाधीराय नमः ॐ महाभोगिने नमः ॐ महाप्रभवे नमः ॐ महावीराय नमः ॐ महातुष्टये नमः ॐ महापुष्टये नमः ॐ महागुणाय नमः ॐ महादेवाय नमः ॐ महाभागवे नमः ॐ महाधर्माय नमः ॐ महेश्वराय नमः ॐ समीपगाय नमः ॐ दूरगामिने नमः ॐ स्वर्गमार्गनिरर्गलाय नमः ॐ नगाय नमः ॐ नागधराय नमः ॐ नागाय नमः ॐ नागेशाय नमः ॐ नागपालकाय नमः ॐ हिरण्मयाय नमः ॐ स्वर्णरेतसे नमः ॐ हिरण्यार्चिषे नमः ॐ हिरण्यदाय नमः ॐ गुणगण्याय नमः ॐ शरण्याय नमः ॐ पुण्यकीर्तये नमः ॐ पुराणगाय नमः ॐ जन्याभृते नमः ॐ जनसन्नद्धाय नमः ॐ दिव्यपञ्चायुधाय नमः ॐ वशिने नमः ॐ दौर्जन्यभङ्गाय नमः ॐ पर्जन्याय नमः ॐ सौजन्यनिलयाय नमः ॐ नलयाय नमः ॐ जलन्धरान्तकाय नमः ॐ भस्मदैत्यनाशिने नमः ॐ महामनसे नमः ॐ श्रेष्ठाय नमः ॐ श्रविष्ठाय नमः ॐ द्रागिष्ठाय नमः ॐ गरिष्ठाय नमः ॐ गरुडध्वजाय नमः ॐ ज्येष्ठाय नमः ॐ धिष्ठाय नमः ॐ वच्छिष्ठाय नमः ॐ द्राघीयसे नमः ॐ प्रणवाय नमः ॐ फणिने नमः ॐ सम्प्रदायकराय नमः ॐ स्वामिने नमः ॐ सुरेशाय नमः ॐ माधवाय नमः ॐ माधवे नमः ॐ निन्निमेषाय नमः ॐ विधये नमः ॐ वेधसे नमः ॐ बलवते नमः ॐ जीवनाय नमः ॐ बलिने नमः ॐ स्मर्त्रे नमः ॐ श्रोत्रे नमः ॐ विकर्त्रे नमः ॐ ध्यात्रे श्रोत्रे नमः ॐ नेत्रे नमः ॐ समाय नमः ॐ असमाय नमः ॐ होत्रे नमः ॐ पोत्रे नमः ॐ महावक्त्रे नमः ॐ रन्त्रे नमः ॐ मन्त्रे नमः ॐ कलान्तकाय नमः ॐ दात्रे नमः ॐ ग्राहयित्रे नमः ॐ मात्रे नमः ॐ नियन्त्रे नमः ॐ अनन्तवैभवाय नमः ॐ गोप्त्रे नमः ॐ गोपयित्रे नमः ॐ हन्त्रे नमः ॐ धर्मजागरित्रे नमः ॐ धवाय नमः ॐ कर्त्रे नमः ॐ क्षेत्रकराय नमः ॐ क्षेत्रप्रदाय नमः ॐ क्षेत्रज्ञाय नमः ॐ आत्मविदे नमः ॐ क्षेत्रिणे नमः ॐ क्षेत्रकराय नमः ॐ क्षेत्रप्रियाय नमः ॐ क्षेमकराय नमः ॐ मरुते नमः ॐ भक्तिप्रदाय नमः ॐ मुक्तिदाय नमः ॐ शक्तिदाय नमः ॐ युक्तिदायकाय नमः ॐ शक्तियुजे नमः ॐ मौक्तिकस्रग्विणे नमः ॐ सूक्तगे नमः ॐ आम्नाय सूक्तिकाय नमः ॐ धनञ्जयाय नमः ॐ धनाध्यक्षाय नमः ॐ धनिकाय नमः ॐ धनदाधिपाय नमः ॐ महाधनाय नमः ॐ महामानिने नमः ॐ दुर्योधनविमानिताय नमः ॐ रत्नाकराय नमः ॐ रत्नरोचिषे नमः ॐ रत्नगर्भाश्रयाय नमः ॐ शुचये नमः ॐ रत्नसाणुनिधये नमः ॐ मौलिरत्नभासे नमः ॐ रत्नकङ्कणाय नमः ॐ अन्तर्लक्षाय नमः ॐ अन्तरभ्यासिने नमः ॐ अन्तर्ध्ययाय नमः ॐ जितासनाय नमः ॐ अन्तरङ्गाय नमः ॐ दयावते नमः ॐ अन्तर्मायाय नमः ॐ महार्णवाय नमः ॐ सरसाय नमः ॐ सिद्धरसिकाय नमः ॐ सिद्धये नमः ॐ साध्याय नमः ॐ सतागधये नमः ॐ आयुप्रदाय नमः ॐ महायुष्मते नमः ॐ अर्चिष्मते नमः ॐ ओषधीपतये नमः ॐ अष्टश्रिये नमः ॐ अष्टभागाय नमः ॐ अष्टगुव्याप्तयशसे नमः ॐ रतिने नमः ॐ अष्टापदाय नमः ॐ स्वर्णाभाय नमः ॐ अष्टमूर्तये नमः ॐ त्रिमूर्तिमते नमः ॐ अस्वप्नाय नमः ॐ स्वप्नकाय नमः ॐ स्वप्नाय नमः ॐ सुस्वप्नफलदायकाय नमः ॐ दुःस्वप्नध्वंसकाय नमः ॐ ध्वस्तदुर्निमित्ताय नमः ॐ शिवङ्कराय नमः ॐ सुवर्णवर्णाय नमः ॐ संभाव्याय नमः ॐ वर्णमुखाय नमः ॐ वर्णसम्मुखाय नमः ॐ सुवर्णमुखरीतीरशिवाध्यातपदाम्बुजाय नमः ॐ दाक्षायणी वचस्तुष्ट्याय नमः ॐ दुर्वासो दृष्टिगोचराय नमः ॐ अम्बरीषव्रतप्रीताय नमः ॐ महाकृतिविभञ्जनाय नमः ॐ महाभिचारकध्वंसिने नमः ॐ कालसर्पभयान्तकाय नमः ॐ सुदर्शनाय नमः ॐ कालमेघश्यामलाय नमः ॐ श्रीमन्त्रभाविताय नमः ॐ हेमाम्बुजधरस्नायिने नमः ॐ श्रीमनोभाविताकृतके नमः ॐ श्रीप्रदत्ताम्बुजस्रग्विने नमः ॐ श्रीकेळये नमः ॐ श्रीनिधये नमः ॐ भवाय नमः ॐ श्रीप्रदाय नमः ॐ वामनाय नमः ॐ लक्ष्मीनायकाय नमः ॐ चतुर्भुजाय नमः ॐ सन्तृप्ताय नमः ॐ तर्पिताय नमः ॐ तीर्थस्नातृसौख्यप्रदर्शकाय नमः ॐ अगस्त्यस्तुतिसंहृष्टाय नमः ॐ दर्शिताव्यक्तभावनाय नमः ॐ कपिलार्चिषे नमः ॐ कपिलवते नमः ॐ सुस्नाताघविपाटनाय नमः ॐ वृषाकपये नमः ॐ कपिस्वामि मनोन्दस्थितविग्रहाय नमः ॐ मणिप्रियाय नमः ॐ अर्थसम्भाव्याय नमः ॐ जनलोकविदायकाय नमः ॐ मणिप्रभाय नमः ॐ मणितेजसे नमः ॐ शुभाभीष्टप्रदाय नमः ॐ यमिने नमः ॐ वारुणक्षेत्रनिलयाय नमः ॐ वरुणाय नमः ॐ वारणार्चिताय नमः ॐ वायुस्थानकृतावासाय नमः ॐ वायुगाय नमः ॐ वायुसंभृताय नमः ॐ यमान्तकाय नमः ॐ अभिजननाय नमः ॐ यमलोकनिवारणाय नमः ॐ यमिनामग्रगण्याय नमः ॐ संयमिने नमः ॐ यमभाविताय नमः ॐ इन्द्रोध्यानसमीपस्थाय नमः ॐ इन्द्र। दृग्विषयाय नमः ॐ प्रभवे नमः ॐ यक्षराट्सरसीवासाय नमः ॐ अक्षयनिधिकोशकृते नमः ॐ स्वामितीर्थकृतावासाय नमः ॐ स्वामिध्ययाय नमः ॐ अधोक्षजाय नमः ॐ वराहाद्यष्ठतीर्थाभिषेविताङ्घ्रिसरोरुगाय नमः ॐ पाण्डुतीर्थाभिषिक्ताङ्गाय नमः ॐ युधिष्ठिरवरप्रदाय नमः ॐ भीमान्धकर्णारूढाय नमः ॐ श्वेतवागणसख्यवते नमः ॐ नकुलाभयदाय नमः ॐ मातृशकदेवाभिवन्दिताय नमः ॐ कृष्णाशपथसन्धात्रे नमः ॐ कुन्तीस्तुतिरताय नमः ॐ दमिने नमः ॐ नारदादिमुनिस्तुत्याय नमः ॐ नित्यकर्मपरायणाय नमः ॐ दर्शिदाव्यक्तरूपाय नमः ॐ वीणानादप्रमोदिताय नमः ॐ षट्कोटितीर्थचर्यावते नमः ॐ देवतीर्थकृताश्रमाय नमः ॐ बिल्वामलजलस्नायिने नमः ॐ सरस्वत्यम्बुसेविताय नमः ॐ तुम्बुरूतकसंस्पर्शजनचित्ततमोपकाय नमः ॐ मत्स्यवामनकूर्मादितीर्थराजाय नमः ॐ पुराणभृते नमः ॐ चक्रध्यायपदाम्बुजाय नमः ॐ शङ्खपूजितपादुकाय नमः ॐ रामतीर्थविकारिणे नमः ॐ बलभद्रप्रतिष्ठिताय नमः ॐ जामदग्न्यसरस्थीर्थजलशेषनतर्पिताय नमः ॐ पापापहारिकीलालसुष्णादाघविनाशनाय नमः ॐ नभोगङ्गाभिषिक्ताय नमः ॐ नागतीर्थाभिषेकवते नमः ॐ कुमारधारातीर्थस्थाय नमः ॐ वटवेशाय नमः ॐ सुमेखलाय नमः ॐ वृद्धस्य सुकुमारत्व प्रदाय नमः ॐ सौन्दर्यवते नमः ॐ सुखिने नमः ॐ प्रियंवदाय नमः ॐ महाकुक्षये नमः ॐ इक्ष्वाकुकुलनन्दनाय नमः ॐ नीलगोक्षीरधराभुवे नमः ॐ वराहाचलनायकाय नमः ॐ भरद्वाजप्रतिष्ठावते नमः ॐ बृहस्पतिविभाविताय नमः ॐ अञ्जनाकृतपूजावते नमः ॐ आञ्जनेयकरार्चिताय नमः ॐ अञ्जनाद्रिनिवासाय नमः ॐ मुञ्जिकेशाय नमः ॐ पुरन्दराय नमः ॐ किन्नरद्वयसम्बन्धिबन्धमोक्षप्रदायकाय नमः ॐ वैखानसमखारम्भाय नमः ॐ वृषज्ञाय नमः ॐ वृषाचलाय नमः ॐ वृषकाय प्रभेत्रे नमः ॐ क्रीटनाचारसम्भ्रमाय नमः ॐ संवर्षलेयवन्यस्थराज्याय नमः ॐ नारायणप्रियाय नमः ॐ दुर्मेधोभञ्जकाय नमः ॐ प्राज्ञाय नमः ॐ ब्रह्मोत्सवमकोत्सुकाय नमः ॐ भद्रासुरशिरक्षेत्रे नमः ॐ भद्रक्षेत्रिणे नमः ॐ सुभद्रवते नमः ॐ मृगयाक्षिणसन्नाहाय नमः ॐ शङ्खराजन्यतुष्टिताय नमः ॐ स्थाणुस्ताय नमः ॐ वैनतेयाङ्गभाविताय नमः ॐ अशरीरवते नमः ॐ भोगेन्द्रभोगसंस्थानाय नमः ॐ ब्रह्मादिगणसेविताय नमः ॐ सहस्रार्कच्छडाभास्वद्विमानान्तस्थिताय नमः ॐ गुणिने नमः ॐ विश्वक्सेनकृतस्तोत्राय नमः ॐ सनन्तनवरीव्रताय नमः ॐ जाह्नव्यादिनदीसेव्याय नमः ॐ सुरेशात्यभिवन्दिताय नमः ॐ सुराङ्गणानित्यपराय नमः ॐ गन्धर्वोद्गायणप्रियाय नमः ॐ राकेन्दुसङ्घासरणखाय नमः ॐ कोमलाङ्घ्रितरोरुगाय नमः ॐ कच्छपप्रपदाय नमः ॐ कुन्दगुल्फकाय नमः ॐ स्वच्छकूर्पराय नमः ॐ मेदुरस्वर्णवस्त्राढ्यखडिदेशस्थमेखलाय नमः ॐ प्रोल्लसच्चुरिकाभास्वत्कडिदेशाय नमः ॐ शुभङ्कराय नमः ॐ अनन्तपद्मजस्ताननाभये नमः ॐ मौक्तिकमालिकाय नमः ॐ मन्दारचाम्पेयमालिने नमः ॐ रत्नाभरणसंवृताय नमः ॐ लम्बयज्ञोपवीदिने नमः ॐ चन्द्रश्रीखण्डलेपवते नमः ॐ वरदाय नमः ॐ अभयदाय नमः ॐ चक्रिणे नमः ॐ शङ्खिने नमः ॐ कौस्तुभदीप्तिमते नमः ॐ श्रीवत्साङ्कितवक्षस्काय नमः ॐ लक्ष्मीसंसृतहृत्तटाय नमः ॐ नीलोत्पलनिभागाराय नमः ॐ शोणाम्भोजसमाननाय नमः ॐ कोटिमन्मथलावण्याय नमः ॐ चन्द्रिकास्मितपूरिताय नमः ॐ स्वधास्वच्छोर्ध्वपुण्ड्राय नमः ओम कस्तूरीतिलकाञ्चिताय नमः ओम पुण्डरीकक्षणाय नमः ओम स्वच्छाय नमः ओम मौलिशोभाविराजिताय नमः ओम पद्मास्ताय नमः ओम पद्मनाभाय नमः ओम सोममण्डलकाय नमः ओम बुधाय नमः ओम मणिमण्डलकाय नमः ओम सूर्याय नमः ओम सूर्यमण्डलसंस्थिताय नमः ओम श्रीपतये नमः ओम भूमिजानके नमः ओम विमलात्यभिसंभृताय नमः ओम जगत्कुटुम्बजनित्रे नमः ओम रक्षकाय नमः ओम कामितप्रदाय नमः ओम अवस्थात्रययन्त्रे नमः ओम विश्वतेजस्वरूपवदे नमः ओम ज्ञप्तये नमः ओम ज्ञेयाय नमः ओम ज्ञानगम्याय नमः ओम ज्ञानातीताय नमः ओम सुरादिगाय नमः ओम ब्रह्माण्डान्तर्बहिर्व्याप्ताय नमः ओम वेङ्कटात्रिकदाधराय नमः ओम लक्ष्मी वेङ्कटेशार्पणमस्तु। ओम श्रियै नमः ओम लोकधात्रे नमः ओम ब्रह्ममात्रे नमः ओम पद्मनेत्रायै नमः ओम पद्ममुख्यै नमः ओम प्रसन्नमुख पद्मायै नमः ओम पद्मकान्त्यै नमः ओम बिल्ववनस्थायै नमः ओम विष्णुपत्न्यै नमः ओम विचित्रक्षोभधारिणे नमः ओम भृतृश्रोण्यै नमः ओम पक्वबिल्वफलापेन तुङ्गस्तन्यै नमः ओम सुरक्तपद्मपत्राभकरपादतलायै नमः ओम सुभाग्यै नमः ओम सुरत्नाङ्गदकेयूरकाञ्चीनूपुरशोभितायै नमः ओम यक्षकर्तमसंलिप्त सर्वाङ्गायै नमः ओम कटकोज्ज्वलायै नमः ओम माङ्गल्याभरणैश्चित्रैर्मुक्ताहारैर्विभूषितायै नमः ओम ताडङ्गैरवतंसैश्च शोभमानमुखाम्बुजायै नमः ओम पद्महस्तायै नमः ओम हरिवल्लभायै नमः ओम ऋग्यजुस्सामरूपायै नमः ओम विद्यायै नमः ओम अभ्युजायै नमः ओम श्री महालक्ष्म्यै नमः ओम पद्मावत्यै नमः ओम श्रीं श्रीं श्रियै नमः। ओम तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यहाद्विपसक्षुराधतं तद्विप्रासो विभञ्जभोजा कृवागुं सचमिन्धते विष्णोरेत्परमं पदं पर्याप्यानन्तरायाय सर्वस्तोमधिरात्रवुत्तममहद्भवति सर्वस्याप्ते सर्वस्य जित्ते सर्वमेव तेनाप्नोति सर्वं जयति। हरिः ओम स्वामिनः स्वस्ति मन्त्रार्थाः सत्याः सफलाः सन्ति भवन्तो महान्तो न गृह्णन्तो अस्य श्रीदेवदेवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपते पुरुषोत्तमस्य श्रीभूमिनीलाधर्मेल्मङ्गा समेत श्री श्रीनिवासस्वामिनः नित्यं पूर्णाराधनं भूयादिति भवन्तो महान्तो न गृह्णन्तो नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवाः अहरहर भवृताः भूयादिति भवन्तो महान्तो न गृह्णन्तो भूतअष्टोत्तरसहस्रनामार्चनेन भगवान् सर्वात्मकः सुप्रीतः सुप्रसन्नो वरदो भूत्वा काश्यपगोत्रोद्भवस्य वेणुगोपालाचार्यशर्मणः भवृतिरस्तु। सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु सत्यायेताशिषः सन्तु सकलकल्याणसमृद्धिरस्तु। वीणावेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ।